नमस्ते। अद्य वाचनादिनं भवति। केरलग्रन्थशाला सङ्घस्य उपज्ञाता प्रचारकश्च आसीत् पी.एन्. पणिक्कर् महोदय। तेषां स्मृतिदिनमेव वयं वाचनादिनं त्वेन आचरामः। ग्रन्थशालां विना एकोऽपि ग्रामः न भवेत् इत्यासीत् अस्य आशयः। तदर्थं मित्रैः साकं प्रतिगृहं गत्वा स्वग्रामे सनातनधर्मम् इति ग्रन्थशालायाः स्थापनम् अकरोत् अयं महात्मा न भवति। अतः प्रतिदिनं दशनिमेषं वाचनाय सर्वे स्थापयन्तु। सर्वेषां वाचनदिनस्य आशंसा। धन्यवादः। राष्ट्रफलानि प्राप्त